श्री गुरुभ्यो नमः। राम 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 सर्वेभ्यः स्वागतम। वेलकम टू लर्निंग टू चैंट श्रीमन्नारायणीयम क्लास 86. We shall begin with the ध्यान श्लोक. गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो श्रीकान्तो मातुलो यस्य जननी सर्वमङ्गला जनकः शङ्करो देवः तं वन्दे कुञ्जराननम् पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि. Shall begin with revision in Dashakam 49. Arjun, will you begin? 49.1. Yes, Arjun, you can start. अथ एकचत्वारिंशत्तमं दशकम् अथ एकोनपञ्चाशत्तमं दशकम् भवत्प्रभावा विदुराहि गोपाः तरुप्रपाताधिकमत्र गोष्ठे अहेतुमुत्पातगणौ विशङ्क्य प्रयातु मन्यत्र मनोवितेनुः. Anna, I cannot see the next slide. May have changed. Okay. तत्रोपनन्दाभिधगोपवर्यः जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति. बृहद्वनं तत्खलु नन्दमुख्याः विधाय गौष्ठीनमथ क्षणेन त्वदन्वितत्वज्जननी निविष्टगरिष्ठयानानुगता विचेलुः. अनो मनोज्ञध्वनिधेनुपालीखुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायतमार्गदैर्घ्यम्. निरीक्ष्य वृन्दावनमीशनन्दत् प्रसूनकुन्दप्रमुखद्रुमौघम्. Together, first two lines together. निरीक्ष्य वृन्दावनमीशनन्दत् प्रसूनकुन्दप्रमुखद्रुमौघम् अमोदथाशाद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभम्. अमोघ. नवाकनिर्व्यूढनिवासभेदेष्वशेषकोपेषु सुखासितेषु वनश्रियङ्गोपकिशोरपाली विमिश्रितः पर्यगलोकथास्त्वम् अरालमार्गागतनिर्मलापां मरालकूजाकृतनर्मलापां निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वम्. मयूरकेकाशतलोभनीयं मयूखमालाशबलं मणीनां विरिञ्चलोकस्पृशमुच्चशृङ्गैः गिरिञ्च गोवर्धनमैक्षथास्त्वम्. समन्ततो गोपकुमारकैस्त्वं समन्ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः
कलिन्दजां राघवतीमवैकाम् राघवती मिवैकाम् वैकाम् तथा विधेऽस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् स रामोऽथ कुमारकैस्त्वं समीरगेहाधिपवाहिरोगात्। इति श्रीमन्नारायणीये वृन्दावनप्रवेशन्नाम एकोनपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। ऋषिता अथ 50तमं दशकं तरलमधुकृद्वृन्दे वृन्दावनेऽथ मनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधर सखो देवः श्रीमन्विचेरिथ धारयन् कवलमुरलीवेत्रन्नेत्राभिरामतनुद्युतिः विहित जगति रक्षन् लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितन्तरुवल्लरी सलिलधरणी गोत्रक्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुल यमुना तीरे गोवर्धनाचलमूर्धसु ललित मुरलीनादः सञ्चारयन् खलु वात्सकम् क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षथाः रभस विलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितम् तमथ चरणे बिभ्रद्विभ्रामयन् मुहुरुच्चकैः कुहचन महावृक्षे चिक्षेपि धक्षत जीवितम् निपतति महादैत्ये चात्यादुरात्मनि तत्क्षणम् निपतनजवक्षुण्णक्षोणीरुहक्षतकानने दिवि परिमिलद्वृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षाद् वर्षन्ति नाम तदा हरे सुरभिलतमा मूर्धन्यूर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति दनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयं नूनं समेति शनैरिति. Good. Shloka 7 we shall begin. There is a new shloka today. Arjun. क्वचन दिवसे भूयो भूयः तरे परुषा तपे भूयस्तरे परुषा तपे तपनतनया पाथः पातुं गताः भवदादयः चलितगरुतं प्रेक्षामासुः
प्रेक्षामासुः बकं खलु विस्मृतम् बकं खलु विस्मृतम् बकं खलु विस्मृतम् क्षितिधर गरुच्छेदे क्षितिधरगरुच्छेदे क्षितिधरगरुच्छेदे कैलासशैलम् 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 इवापरम् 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 क्वचन दिवसे भूयः क्वचन दिवसे भूयः क्वचन दिवसे भूयः भूयस्तरे परुषातपे भूयस्तरे परुषातपे भूयस्तरे परुषातपे तपनतनयापाथः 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 पातुं गता भवदादयः पातुं गता भवदादयः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुः चलितगरुतं प्रेक्षामासुः चलितगरुतं प्रेक्षामासुः बकं खलु विस्मृतम् बकं खलु विस्मृतम् बकं खलु विस्मृतम् क्षितिधर गरुच्छेदे क्षितिधरगरुच्छेदे क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् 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 क्वचन दिवसे भूयः क्वचन दिवसे भूयः क्वचन दिवसे भूयः भूयस्तरे परुषातपे भूयस्तरे परुषातपे भूयस्तरे परुषातपे क्वचन दिवसे भूयो भूयस्तरे परुषातपे क्वचन दिवसे भूयो भूयस्तरे परुषातपे क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनयापाथः पातुम् तपनतनयापाथः पातुम् तपनतनयापाथः पातुम् गता भवदादयः गता भवदादयः गता भवदादयः चलितगरुतम् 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 प्रेक्षामासुर्बकं खलु विस्मृतम् प्रेक्षामासुर्बकं खलु विस्मृतम् प्रेक्षामासुर्बकं खलु विस्मृतम् चलितगरुतं प्रेक्षामासुर्बकं खलु विस्मृतम् चलितगरुतं प्रेक्षामासुर्बकं खलु विस्मृतम् चलितगरुतं प्रेक्षामासुर्बकं खलु विस्मृतम् क्षितिधरगरुच्छेदे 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 कैलासशैलमिवापरम् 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 क्षितिधरगरुच्छेदे कैलासशैलमिवापरम्
क्षितिधर गरुच्छेदे कैलासशैलमिवापरम् क्षितिधर गरुच्छेदे कैलासशैलमिवापरम् क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पाथः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुर्बकं खलु विस्मृतम् क्षितिधर गरुच्छेदे कैलासशैलमिवापरम्. Good. Somebody says Shaila is missing. I think they refer to the last Kailasa Shailam. The Shaila is missing. If it is missing, it has to be added, because if that is missing, the Chandas will not hold. So the meaning will be fine, but the Chandas will not hold if the Shaila, if those two letters are not there. Shloka 8, Amogha. Pibati Salilam. पिबति सलिलम् गोपव्राते गोपव्राते भवन्तमभिद्रुतः सकिल निगिलन् अग्निप्रख्यम् पुनर्द्रुतमुद्वमन् दलयितुमगात् त्रोट्याः कोट्या तदाशु भवान् विभो खलजनभिदा चुञ्चुश्चञ्चू प्रगृह्य ददारतम् पिबति सलिलम् गोपव्राते भवन्तमभिद्रुतः सकिल निगिलन् अग्निप्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात् त्रोट्याः कोट्या तदाशु भवान् विभो खलजनभिदा चुञ्चुश्चञ्चू
खलजनभिदा चुञ्चुश्चञ्चू खलजनभिदा चुञ्चुश्चञ्चू खलजनभिदा चुञ्चुश्चञ्चू प्रगृह्य ददारतम् प्रगृह्य ददारतम् प्रगृह्य ददारतम् पिबति सलिलं गोपव्राते पिबति सलिलं गोपव्राते पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः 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 पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः सकिल निगिलन् सकिल निगिलन् अग्निप्रख्यं पुनर्द्रुतमुद्वमन् अग्निप्रख्यं पुनर्द्रुतमुद्वमन् अग्निप्रख्यं पुनर्द्रुतमुद्वमन् सकिल निगिलन्नग्निप्रख्यं पुनर्द्रुतमुद्वमन् सकिल निगिलन्नग्निप्रख्यं पुनर्द्रुतमुद्वमन् सकिल निगिलन्नग्निप्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्याः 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 कोट्या तदाशु भवान् विभो कोट्या तदाशु भवान् विभो कोट्या तदाशु भवान् विभो दलयितुमगात्रोट्याः कोट्या तदाशु भवान् विभो दलयितुमगात्रोट्याः कोट्या तदाशु भवान् विभो दलयितुमगात्रोट्याः कोट्या तदाशु भवान् विभो खलजनभिदा चुञ्चुः खलजनभिदा चुञ्चुः खलजनभिदा चुञ्चुः चञ्चू प्रगृह्य ददारतम् चञ्चू प्रगृह्य ददारतम् चञ्चू प्रगृह्य ददारतम् खलजनभिदा चुञ्चुश्चञ्चू प्रगृह्य ददारतम् खलजनभिदा चुञ्चुश्चञ्चू प्रगृह्य ददारतम् खलजनभिदा चुञ्चुश्चञ्चू प्रगृह्य ददारतम् पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः सकिल निगिलन्नग्निप्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्याः कोट्या तदाशु भवान् विभो खलजनभिदा चुञ्चुश्चञ्चू प्रगृह्य ददारतम् Good. Now, Shloka 9, Rishita. सपदि सहजाम् सपदि सहजाम् संद्रष्टुं वा मृतां खलु पूतनाम् भृतां खलु पूतनाम्
अनुजमघम् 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 अप्यग्रे गत्वा अप्यग्रे गत्वा अप्यग्रे गत्वा प्रतीक्षितुमेव वा प्रतीक्षितुमेव वा प्रतीक्षितुमेव वा शमननिलयम् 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 याते तस्मिन् याते तस्मिन् याते तस्मिन् बके सुमनो गणे बके सुमनो गणे बके सुमनो गणे किरति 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 सुमनो वृन्दम् सुमनो वृन्दम् सुमनो वृन्दम् वृन्दावनात् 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 गृहमय्यथाः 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 सपदि सहजां सन्द्रष्टुम् सपदि सहजां सन्द्रष्टुम् सपदि सहजां सन्द्रष्टुम् वामृतां खलु पूतनाम् वामृतां खलु पूतनाम् वामृतां खलु पूतनाम् अनुजमघमप्यग्रे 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 गत्वा प्रतीक्षितुमेव वा गत्वा प्रतीक्षितुमेव वा गत्वा प्रतीक्षितुमेव वा शमननिलयं याते शमननिलयं याते शमननिलयं याते तस्मिन् बके सुमनो गणे तस्मिन् बके सुमनो गणे तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दम् किरति सुमनो वृन्दम् किरति सुमनो वृन्दम् वृन्दावनाद्गृहमय्यथाः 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 सपदि सहजां सन्द्रष्टुं वा सपदि सहजां सन्द्रष्टुं वा सपदि सहजां सन्द्रष्टुं वा मृतां खलु पूतनाम् मृतां खलु पूतनाम् मृतां खलु पूतनाम् सपदि सहजां सन्द्रष्टुं वा मृतां खलु पूतनाम् सपदि सहजां सन्द्रष्टुं वा मृतां खलु पूतनाम् सपदि सहजां सन्द्रष्टुं वा मृतां खलु पूतनाम् अनुजमघमप्यग्रे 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 गत्वा प्रतीक्षितुमेव वा गत्वा प्रतीक्षितुमेव वा गत्वा प्रतीक्षितुमेव वा अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते शमननिलयं याते शमननिलयं याते
तस्मिन् बके सुमनो गणे तस्मिन् बके सुमनो गणे तस्मिन् बके सुमनो गणे शमन निलयं याते तस्मिन् बके सुमनो गणे शमन निलयं याते तस्मिन् बके सुमनो गणे शमन निलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दम् किरति सुमनो वृन्दम् किरति सुमनो वृन्दम् वृन्दावनाद्गृहमय्यथाः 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 किरति सुमनो वृन्दम् वृन्दावनाद्गृहमय्यथाः किरति सुमनो वृन्दम् वृन्दावनाद्गृहमय्यथाः किरति सुमनो वृन्दम् वृन्दावनाद्गृहमय्यथाः सपदि सहजां संद्रष्टुं वामृतां खलु पूतनाम् अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमन निलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दं वृन्दावनाद्गृहमय्यथाः Good. Shloka 10, 50.10. ललितमुरलीनादम् ललितमुरलीनादम् दूरात् दूरात् निशम्य वधूजनैः निशम्य वधूजनैः त्वरितमुपगम्य त्वरितमुपगम्य आरादारूढ आरादारूढ मोदमुदीक्षितः मोदमुदीक्षितः जनितजननी जनितजननी नन्दानन्दः नन्दानन्दः समीरणमन्दिर समीरणमन्दिर प्रथितवसते शौरे दूरीकुरुष्व दूरीकुरुष्व ममामयान् ममामयान् ललितमुरलीनादम् ललितमुरलीनादम् दूरान्निशम्य वधूजनैः दूरान्निशम्य वधूजनैः वधूजनैः त्वरितमुपगम्यारात् आरात् त्वरितमुपगम्यारात् आरूढ मोदमुदीक्षितः
जनित जननी नन्दानन्दः जनित जननी नन्दानन्दः जनित जननी नन्दानन्दः समीरणमन्दिर समीरणमन्दिर प्रथितवसते शौरे प्रथितवसते शौरे दूरीकुरुष्व ममामयान् दूरीकुरुष्व ममामयान् ललितमुरलीनादम् ललितमुरलीनादम् दूरान्निशम्य वधूजनैः दूरान्निशम्य वधूजनैः ललितमुरलीनादम् दूरान्निशम्य वधूजनैः ललितमुरलीनादं दूरान्निशम्य वधूजनैः ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्यारात् त्वरितमुपगम्यारात् आरूढमोदमुदीक्षितः आरूढमोदमुदीक्षितः त्वरितमुपगम्यारादारूढमोदमुदीक्षितः त्वरितमुपगम्यारादारूढमोदमुदीक्षितः जनित जननी नन्दानन्दः जनित जननी नन्दानन्दः जनित जननी नन्दानन्दः समीरणमन्दिरप्रथितवसते समीरणमन्दिरप्रथितवसते शौरे दूरीकुरुष्व ममामयान् शौरे दूरीकुरुष्व ममामयान् शौरे दूरीकुरुष्व ममामयान् जनित जननी नन्दानन्दः समीरणमन्दिरप्रथितवसते शौरे दूरीकुरुष्व ममामयान् जनित जननी नन्दानन्दः समीरणमन्दिरप्रथितवसते प्रथितवसते शौरे दूरीकुरुष्व ममामयान् जनित जननी नन्दानन्दः मन्दिरप्रथितवसते शौरे दूरीकुरुष्व ममामयान् ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्याराधारूढ मोदमुदीक्षितः ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्याराधारूढ मोदमुदीक्षितः
जनित जननी नन्दानन्दः समीरणमन्दिर प्रथित वसते शौरे दूरीकुरुष्व ममामयान् इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये वत्सासुर वत्सासुर बकासुरयोः बकासुरयोः वधन्नाम वधन्नाम पञ्चाशत्तमं दशकम् पञ्चाशत्तमं दशकं समाप्तम् इति श्रीमन्नारायणीये बकासुरयोर्वधं नाम पञ्चाशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते। I shall repeat the whole of 50th dashakam now, and then we will revise all the, not all, today we will start with the revision. We will start with the revision of dashakams 1 to 3, 1, 2 and 3, and then from next class I will tell you, we will have 3 classes of revisions hopefully. 15, 16 dashakams per class we can do, I hope. I don't know. We shall hopefully do about 15 dashakams per class. So now we shall begin. I shall repeat dashakam 50 for recording, and then we will go on to that. And then after that, if there are some questions from participants, we will take. Atha panchashattamam dashakam tarala madhukrit vrinde vrindavane thamanohare पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधर सखो देवः श्रीमन्विचेरिथ धारयन् गवलमुरलीवेत्रन्नेत्राभिरामतनुद्युतिः विहित जगती रक्षं लक्ष्मीकरम्बुजलालितम् ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितन्तरुवल्लरी सलिलधरणी गोत्रक्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुल यमुना तीरे गोवर्धनाचलमूर्धसु ललित मुरलीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षथाः रभस विलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि बलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितम् तमथ चरणे बिभ्रामयन् मुहुरुच्चकैः कुहचन महावृक्षे चिक्षेपिथ क्षतजीवितम् निपतति महादैत्ये जात्या दुरत्मनि तत्क्षणम् निपतन जवक्षुण्ण क्षोणीरुह क्षतकानने दिवि परिमिलद्वृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षाद् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धन्यूर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति दनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात्
कुसुमनिकरः सोऽयन्नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषा तपे तपनतनया पाथः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुर्बकं खलु विस्मृतम् क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् पिबति सलिलं गोपभ्राते भवन्तमभिद्रुतः स किल निगिलन्नग्निप्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्याः कोट्या तदाशु भवान् विभो खलजनभिदा चुञ्चुश्चञ्चू प्रगृह्य ददारतम् सपदि सहजां संद्रष्टुं वामृतां खलु पूतनाम् अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दं वृन्दावनगृहमय्यथा ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्य राधारूढमोदमुदीक्षितः जनितजननी नन्दानन्दः समीरणमन्दिरप्रथितवसते शौरे दूरीकुरुष्व ममामयान् इति श्रीमन्नारायणीये वत्सासुरबकासुरयोर्वधन्नाम पञ्चाशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते. So till here we have finished. 50 dashakams is halfway through, or yeah, halfway through Narayani, almost exactly. So Sarvebhyo Shubhashayaha. So it is a combined effort that we have finished till here, and many of you, I think till now, 13 of them have memorized all 40 dashakams, and about another 4 of them have just few dashakams remaining. So that is actually very good. We have more around 15 to 20 people who have memorized almost everything, all the memorization tests that have been completed till now. So congratulations to all who have finished all of them. The blessings of Guru Vayurappa are always there. And we will have Parayam test. I will send out a mail this week. I will send out a mail. It will be, so this is November 27th, December 4th and 11th, we will have the revision. So the test will be right after 11th. So between 11th and 20th, we will have the Parayanam tests. So all of them who are going to attend the test, please prepare yourselves. You will be, I will be sending out the mails for registration this week sometime. And then all the rules and all, slowly next class I will clarify some rules. Along with the mail, you will get some set. Story, don't worry too much. Those who have previous, those who have attended memorization, can you attend Parayanam? That is a usual question. It is not needed. Since you have already memorized, there is no point in attending Parayanam. Once it is already there in the head, the book is no longer needed. Our tradition has always been oral, so it should be there in the memory. Once it is committed to memory, the referring book should be reduced as much as possible. So that is the point of memorization test. And once you have actually committed to memory, for revision, yes, you can use, but the whole point is when you're doing some other work, when you're going somewhere, you can always recite. And if you are talking to someone or if you are remembering something, you can quote verses from anywhere. You can remember those verses. That is the point. And with respect to somebody asking for meaning, there is a separate, I am doing the discourses on meaning, which have been completed till Dashakam 29. I think tomorrow I will have a discourse. The mail will come out shortly. That is tonight or tomorrow morning, you will all get a mail regarding that. And the discourse, as usual, will be from around 6:30 to 8 p.m. So tomorrow is Sunday, today is 20th, 21st Sunday. Okay, we might have a discourse session from Dashakam 30 till wherever it goes, maybe 3 or 4 Dashakams. And continuously we will have discourses over the next few weeks. That is the plan.
So from Dashakam 30, we will have discourse. That is the meaning part of it. So meaning is not being given here. That is discourse in English. So we will have it from tomorrow. So I will send out the meaning. You can tell it to anyone who is not attending the course. Also, since the discourse is live on YouTube, you can share it with any person, and then they all can attend the discourse. It is not directly related to the class. I will set it up, and I will send you all the links and those things. Anyway, it will be on the Vyoma YouTube channel. You can subscribe, and anyway you will get the notification regarding that. Dashakams 40 to 45, the memorization will be in the first week. I want to have it before the Parayan test starts. That is around maybe after December 4th class in that week. So from 5th to 10th December, if we can have. I hope all of you, that is ample time. And it's not ample like previous tests. We have had only 1 month. We would have had only 1 month since the previous test. But those who are memorizing, I hope that is a good time. You have 2 more weeks from now on, more than 2 weeks you have. So that should be possible. Okay. So any other clarification, we will see after the revisions of these first 3 Dashakams. So I will tell the first shloka, and then from there Amogha and Arjuna will take up the first Dashakam. Okay. I hope all of you can see the screen. It is 2 Word documents that are open. Right. Should I give it in some other format? No, this is, I think this should do. Right. Sanskrit on the right and English on the left. Om Shri Paramatmane Namaha. सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे अन्तभाग्यं जनानाम्. Arjun, take it. Continue. Shloka 2. Shloka 3, Amogha, and so on. एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम् एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीश मेवाश्रयामः. सत्त्वं यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशश्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद्यदच्छादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते. निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन्. निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्याः संशुद्धमंशङ्कमपि तमतिरोधाचकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिम विभवा कुण्ठवैकुण्ठरूपम्. तत्ते प्रत्यग्रधाराधरललितकलायावलीकेलिकारं
लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीलानिलयनममृतस्यन्दसन्तोषमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारणाथ कष्टाते सृष्टिचेष्टा बहुतर भवखेदावह जीवभाजाम् इत्येवं पूर्वमालोचितमजितमजा नैव मद्याभिजाने नो चेज्जीवः कथं वा मधुरतरमिदं त्वद्वपुश्चित्रसार्द्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानप्यर्थान् कामानजस्रम् वितरति परमानन्दसान्द्राङ्गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वम् क्षुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वञ्चात्मा राम एवेत्यतुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजः संहारि विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वितीयं दशकम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटलः श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कितः श्रीमद्बाहुचतुष्कसङ्गतगदाशङ्खारिपङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छितम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादं मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्यापत कष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमजातचापलबलात् चापल्यवार्तोदभूत्
लक्ष्मीस्तावकरामणीयकहृदैवेयं परेष्वस्थिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनम् त्वद्रूपं परचित्रसाजनमजं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदजते रोमाञ्चयत्यङ्गकम् जासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयाद्भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामनियतः स्वधर्मचरणं यत्कर्मयोगाभिधम् तद्दूरेत्यफलं यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मलाः बोधे भक्तिपथेऽथवाप्युचिततामायान्ति किन्तावता क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ती विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसार्द्रता द्रुततरं वातालजाधीश्वर इति श्रीमन्नारायणीये भगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः. We shall stop with that. Ram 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 Sarvebhyah. We shall continue with the revision of Dashakam 3 from next class itself. So we will have 48 Dashakams remaining. Hopefully we will be able to do 16 in a class. If some is remaining, we will have to push it to the 4th week. Nonetheless, the Parayam test will be from 12th of December. Okay, so that is kind of fixed date. Though with regard to judges and other things, we will have to discuss. And slowly, the exact dates will come out. So tentative dates are from 12th of December. Any student has any other clarification? I don't think there is much to clarify. Most of it we have taken. So, okay. Few people have raised their hands. We will take those questions. Shobha and then Kalyani. Shobha, you can unmute yourself and speak. Then Kalyani can unmute. After Shobha, Yeah. Kalyani. We can take any 1 to 25 Dashkam or otherwise 26 to 50. Is it okay? Anything? Anything means all 25, not anything. 26 to 50 No, means no. we will ask you Yeah, from anywhere. I know 20. Yeah, 25. First to 25 or 26 to 50. 26 to 50 you must take. If you have not given 1 to 25, you can give that also. Okay, both I can try, right? You can give both, yes. 26 to 50 is compulsory. 1 to 25, if you have not given, you can take it again. Take it also. Okay. Not Okay, okay. Thank you. Thank you. Dhanyawad. Kalyani. Ram Ram ji. Ram Ram. In Dashakam 50, Shloka 8, third line,
In your script, it is mentioned that Tadatu, Tadashu. In my book, it is written as Tadatu Bhavan. Okay. Tadatu. Ashu is a better reading. The one that is there on this screen is a better reading. Okay. Thank you, Ji. Thank you, Ji. Panchanadam Mahodaya and then Vidya Lakshmi. Okay. Can you go to the last one where Janani was saying? Yes. Now come to the second line. Is it a Ah. Samastapada or you can break it? No, it is not. There is a Samastapada. Arudha Moda Mudikshitaha is Samastapada. Correct. So it's not Tvaritam for is separate. recitation. Upagamya is separate. Arat is separate. So in order for recitation easier, but actually she was trying it. I also tried to repeat the second line. So it is better to split it at Tvaritam Upagamya Radha Audan. You can stop at Arat. That is a good stop. Tvaritam Upagamya Arat. Arudha Moda Mudikshitaha. So I was just Yeah, if you find it difficult either with the breath or with the whole pronunciation, Arat is a good place to stop. Dhanyawad. Thank you. Then, Vidya Lakshmi. Ram Ram Guruji. This is with reference to Shloka 3 of Dashakam 2. I am learning Dashakams from the beginning just now. So the third Shloka, the line is Saundaryottaropi Sundarataram Tvadrupam Ashcharyataha. It is Saundaryotaratopi. Astu. Saundaryotaratopi Sundarataram Tvadrupam Ashcharyataha Apyascharyam Bhuvanena Kasya Kutukam. So if I am stopping at Tvadrupam Ashcharyataha, then Apyascharyam. So the Sandhi split is correct or not? The Sandhi split is absolutely correct. What happens is if you put the api in the next line, there is one extra akshara for the chandas, nothing else. So little one extra, that raga will not come exactly on point. Not so wrong that stopping at this point is not correct. We have to read it continuously. So if you want to stop, you can stop. There is nothing. It's not a big mistake. There is no mistake. Dhanyavadaha. Venkateshwaran, then Sundaravalli. Sir, Namaskaram, sir. Two doubts. Yes. This mail notification will about this Parayanam test will come to all earlier Parayanam testees. And everyone, basically everyone who is registered for the course, it will come. Okay. Sometimes the email doesn't come, that's why. Usually it comes, it goes to 2,100 plus people. That is class only 200 people attend. If the mail goes to more than 2,000 people. Now for the memorization test results, if you have received last week, I sent out a mail I think 3 days ago or something. If you have received that mail, then you will receive this also. Sir, 50th test mail. Then please check your spam folder, update folder, some folder. Then also it is not there. Then please mail support at Vyoma Labs. Sir, 50th Dashakam, 9th Shloka, the first line, you will split after Va. That means it will be, it's not 8-9, but 9-8. Am I right? That is simply while teaching I split it. Usually you can split it. You have to stop it at Sapadi Sahajam Sandrashtum. That is better. Even Sandrashtum. That itself is 9. Sapadi is 3, Sahajam 3, Sandrashtum 3. It's actually you will have to stop somewhere at Sapadi Sahajam Sandrashtumba. So that's how it happens. The Yati does not always, the word does not end at the Yati. Yes. You will have to stop at Sandrash and then Tumba you have to start. So that cannot be done. So there is nothing, technically there is nothing wrong in that. No, technically there is nothing wrong. Yati is just a place where you may be able to take a pause. It's not, it is not a rule that should be applied. Okay. It might come in between. In many places it comes in between the pada only. So it will not do much. Okay. Ram Ram Guruji, Sundarvalli here. Namaskaram.
So my question is, last time when we did the Parayanam test, luckily I did decently well. But after that, we came to know that people who learned all 100 somewhere came here to just give the test. So my request is, when can you tell the judges to separate people who are just learning now versus ones who already learned so many years back and they just came to give the test, so that we are judged equally, like judged separate? One thing is, it is difficult. If we judge us, they should reply honestly. If they do say that, it is different. And some people who are learning now say better than people who have learned 100. Many people I have seen who have learned all the 100, they have not learned with the exact pronunciation. So there are many people actually I have seen, their pronunciation is not so good. And people who are learning now are doing a far better job. So it is somewhat in between. But yes, I will discuss this point that you have raised. I will discuss it with the judges and see how we go about it. Yeah, that way they can say, are you learning it for the first time or are you revising? That way they can judge separately, just to make sure. Thank you, Guruji. And as I texted, it's a blessing to be in your satsangam and touch 50th Dasakam. So it's all Narayaniya, like Guru Ayurappa's blessing and Narayaniyam's power. And that's giving us with satsangam. Guru Ayur Ekadashi also will come, the Guru Narayan Dinam also, I think in that week when we have this test. Correct. Last time I remember when the test was going on, those 3 days were continuous Narayanam, non-stop Parayanam. It was beautiful even to just listen in fathers chanting and all that. So thank you so much. Ram Ram. Dhanyavad. Jyoti Shanai and then Corona. Somebody has named themselves Corona. Okay. After Jyoti Shanai. Ram Ram Guruji. Ram Ram. Yeah, Dashakam 50, verse number 9. Yes. Dashakam 50, verse 9, the last 9 in the English version and the Sanskrit. For me it says Vrindavanat T. So it should be T or D. Vrindavanat. No, whatever is on the screen is correct. Vrindavanad. When split it is Vrindavanat. So that is not wrong. When we split, I think the first time I did split, I don't know whether I did, but I seem to remember Vrindavanat when you split. But the Sandhi happens, the T changes to D. Okay, no, the pronunciation I understand, but I think my script I have to change from D to T, right? Yeah, the script also, if they've written that those two words separately, they're allowed to write it as T. That's what I'm trying to say. Oh, it's written separately, so that's why it's written as T. Okay. I got it. Yeah, I got it. It is written separately. Okay. Thanks, Guruji. So if it's together, then it's a D. If it is separate, it's a T. Correct. So, yeah, so the book is correct. Okay. Thanks. Ram. Next, Corona. Namaste, Guruji. My name is Vijay Lakshmi. I just kept the password as Corona. So it came like that. Because the new system, this Zoom system, I had to. Oh, wait, suddenly I'm not able to hear you. Can you hear me now, Guruji? Very low. In the beginning, it was very nice, and now suddenly it has gone. Tell me. No, this regarding the mail you had sent, you said, but I have not received any mail regarding this memorization test. I was checking the mail now, but I didn't. There's no mail there regarding. If registered test on the course page, you should be receiving. If you are not receiving, please mail support at Vyoma Labs or mail me also Vyoma. I will try to add because I want to take part in the Parayanam test. So that's what I was wondering. I've not received this test. This thing I didn't get any mail. Don't worry. Anyway, once the Parayanam test is announced, I will also in the class I will give the link to the Google Forms or whatever has to be registered. But still, it is good to be receiving mails because there are many other updates also that come along with it. Yeah. So, please mail support at Vyoma Labs. Okay, sir. Thank you. Thank you. Ram Sarve. I think that is the raising hand. Anybody else have any meanings on this thing? Yeah. Ram Sarvebhya Shubhamastu Narayana Akhila Guru Bhagavan Namaste. We shall meet again next Saturday.